खड्गं चक्रगदेषु चापपरिघान् शूलं भूसुण्डिं शिरः शङ्खं सन्ददधिं कुरैस्त्रिनयनां सर्वाङ्गभूषावृताम् यामस्तौ स्वपिते हरौ कमलजोहन्तुं मधुं कैडभम् नीलाष्मद्युतिमास्य पाददशकाम् सेवे महाकाळिकाम् सद्यश्चिन्नशिर कृपाणमभयम् हस्तेर्वरं बिभ्रतिम् घोरास्यां शिरसां स्रजा सुरामुन्मुक्त सृक्या सृक् प्रवहाम् श्मशाननिलयां श्रुत्यो कृतिम् श्यामाङ्गीं कृतमेखलाम् शवकरैर्देवीं भजे कालिका रक्ताङ्गीं रक्तवस्त्राम् करिवर विलसत् कुण्डलां चण्डदंष्ट्राम् कण्डोद्यन्मुण्डमालाम् परिसर विलसद् भूत पैशाच वृन्दाम् घोरां घोराटहासां करकलिदकपालासि रौद्रां त्रिनेत्रां शत्रूणां प्राणहन्द्रिं शिशु शशिमकुडां कालिम् मेघसमप्रभां त्रिनयनां वेतालकण्ठस्थितां घड्गं खेडकपालदारिकशिरः कृत्वा कराग्रेषु च भूतप्रेद पिशाच मातृसहितां कृतां वन्दे दुष्टमसूरिकादिविपदाम् संहारिणीम् ्रीं भं भद्रकाळे नमः ॐ श्मशानकालिकालि भद्रकालिकपालिनी गुह्यकालि महाकालि कुरुकुल्या विरोधिनी कालिका कालरात्रिश्च महाकाल निदम्बिनी कालभैरव भार्या च कुलवत्म प्रकाशिनि कामदा कामिनी काम्या कमनीय सुभाविनी कस्तूरीरसनीलाङ्गि कुञ्जरेश्वरगामिनी ककारवर्ण का सर्वाङ्गी कामिनी कामसुन्दरी कामार्ता कामरूपा च कामधेनुकलावधि कान्दा कामस्वरूपा च कामाख्या कुलपालिनी कुलीना कुलवत्यम्बा दुर्गा दुर्गार्तिनाशिनी कौमारी कुलजा कृष्ण कृष्ण देहा कृशोदरी कृशाङ्गी कुलिशाङ्गी च कृङ्कारी कमला कला कराळस्ता कराळी च कुलकान्दा अपराजिता उग्र चोग्र प्रभा दीप्ता विप्रचित्ता महाबला नीलाघना बलाका च मात्रा मुद्रा पिता असिदा ब्राह्मी नारायणी भद्रा सुभद्रा भक्त वल्सला माहेश्वरी च चामुण्डा वाराही नारसिंहिका वज्राङ्गी वज्रगङ्गाळी नृमुण्डस्रग्विणी शिवा मालिनी नर मुण्डाली गलद्रक्त विभूषण रक्त, रक्त चन्दन सिक्ताङ्गी सिन्दूरारुण मस्तग घोररूपा घोर दंष्ट्रा घोरा घोर तराशुभा महादंष्ट्रा महामाया सुदधि युग दन्दुरा सुलोचना विरूपाक्षि विशालाक्षि त्रिलोचना शारदेन्दु प्रसन्नास्या स्फुरद स्मेराम्बुजेक्षणा अट्टहास प्रसन्नास्या स्मेर वक्त्रा सु भाषिणि प्रसन्न पद्मवदना स्मिदास्य प्रियभाषिणि कोडराक्षी कुलश्रेष्ठ महदि बहुभाषिणि सुमदि कुमदिश्चण्ड चण्ड प्रचण्डा चण्डिगा चण्डी चर्चिगा चण्ड वेगिनी सुकेशी मुक्तकेशी च दीर्घकेशी महत्कजा प्रेतदेहा कर्णपूर प्रेतपाणि सुमेखला प्रेदासन प्रिय प्रेद प्रेत भूमि कृतालया श्मशानवासिनी पुण्य पुण्यदा कुलपण्डिता पुण्यालया पुण्यदेहा पुण्यश्लोकी च पावनी पुत्रा पवित्रा परमा पुरा पुण्यविभूषणा पुण्यलाम्नी भीदिहरा वरदा घड्गपाणिनी त्रिमुण्ड हस्त शस्ता चिन्न मस्त सुनासिका दक्षिणा श्यामला श्यामा शान्दा पीनोण्ड दी दिगम्बरा घोर रावा श्रीकान्द रक्तवाहिनी घोरारवा शिव खड्गा विशङ्गा मदनाधुरा मत्त प्रमत्त प्रमदा सुधा सिन्धु निवासिनी अधिमत्त महामत्त सर्वाकर्षणकारिणि गीत प्रिया प्रेद नृत्य परायण चतुर्भुजा दशभुजा अष्टादशभुजा तदा कात्यायनी जगन्मादा जगदि परमेश्वरी जगद्बन्धुर् जगदानन्दकारिणी जन्मन्मयी हैमवदी महामाया महामहा नागयज्ञोपवेदाङ्गि नागिनी नागशायिनी नागकन्या देवकन्या गन्धर्वी किन्नरेश्वरी मोहरात्रिर् महारात्रि दारुणा भासु राम्बरा विद्याधरी वसुमती यक्षिणी योगिनी जरा राक्षसी डागिनी वेदमयी वेदविभूषणा श्रुति स्मृतिर् महाविद्या गुहविद्या पुरादनी चिन्द्या अचिन्द्या स्वदा स्वाहा निद्रा तन्द्रा च पार्वती अपर्णा निश्चला लोला सर्वविद्या तपस्विनी गङ्गा काशी शजि सीता सदि सत्यपरायणा सु नीति सुनीति सुरुचिर् तुष्टि पुष्टिर् धृति क्षमा वाणी बुद्धिर् महालक्ष्मी लक्ष्मी नील सरस्वती स्रोतस्वती सरस्वती आतङ्गि विजया जया नदी सिन्धु सर्वमयि तारा शून्यनिवासिनि शुद्धा तरङ्गिणि मेधा लागिनि बहुरूपिणि स्थूला सूक्ष्म सूक्ष्मतरा भगवत्यनुरूपिणि परमाणु स्वरूपा चिदानन्दस्वरूपिणि सदानन्दमयि सत्या सर्वानन्द स्वरूपिणि सुनन्दानन्दिनी स्तुत्या स्तवनीय स्वभाविनी, रङ्गिणि टिणि चित्रा विचित्रा चित्ररूपिणी पद्मा पद्मालया पद्ममुखि पद्मविभूषण दागिनी शागिनी क्षान्दा रागिनी रुधिर प्रिया भ्रान्तिर्भवानी रुद्राणि मृडानि शत्रुमर्दिनि उभेन्द्राणि महेन्द्राणि ज्योत्स्ना चन्द्र सूर्यात्मिका रुद्रपत्नी रौद्री स्त्री प्रकृति पुमान् शक्तिर्मुक्तिर् मदिर्मादा भक्तिर्मुक्ति पतिव्रता सर्वेश्वरी सर्वमादा सर्वाणि हरवल्लभा वल्लभा सर्वज्ञा सिद्धिदा सिद्धा भव्या भाव्या भयापः कर्त्री हर्त्री पालयित्री शर्वरी तामसी दया तमिश्र तामसि धीरा तपस्विनी चार्वाङ्गी चञ्जला लोल चारु चरित्रिणी ्रपावधि लज्जा विलज्जा हर सत्यवदी धर्मनिष्ठा श्रेष्ठा निष्ठुर गरिष्ठा दुष्ट संहर्त्रि विशिष्टा श्रेयशीघृणा भीमा भयानग भीम नादिनी भि भी वागीश्वरी श्रीर्यमुना यज्ञकर्त्री यजुप्रिया रुत्सामा धर्व निलया रागिणी शोभनासुरा नासुरा कलकण्डी कम्बुकण्डी वेणुवीणा परायणा वंशिनी वैष्णवी स्वच्छा धात्री त्रिजगदीश्वरी मधुमधि कुण्डलिनी रुद्धि शुद्धि शुचि स्मिता रम्भोर्वशी रदि राम रोहिणी रेवति मघ शङ्खिनी चक्रिणी कृष्णा गदिनि पत्मिनी दधा शूलिनि परिघ्रास्त्रा च पाशिनी शार्दपाणिनि पिनाग धारिणि धूम्रा सुरभि वनमालिनी रथिनि समर वेगिनी रणपण्डिता जड नी वज्रिणी नील ला लावण्याम्बुद बलिप्रिया सदा पूज्या दैत्येन्द्र महिनी तदा महिषासुर संहर्त्रि कामिनी रक्त दन्दिका रक्तबारुधि रक्ताङ्गी रक्तगर्पर धारिणी रक्तप्रिया मांस वृषवाहिनी व्याघ्रत्वगम्बराचीन चैलिनी सिंहवाहिनी वाम देवी महादेवी गौरी सर्वज्ञ भामिनि बालिका तरुणि वृद्धा वृद्धमादा माधा जरातुरा सभ्रुर्विलासिनि ब्रह्मवादिनि ब्राह्मिणी सति सुप्तवदि चित्रलेखा लोपा मुद्रा सुरेश्वरी अमोघा अरुन्धति तीक्ष्णा भोगवत्यनुरागिणी मन्दागिनी मन्दहासा ज्वाला मुख्या असुरान्दगा मानदा मानिनी मान्या माननीया मधातुरा मदिरा मेधुरोन्मादा मेध्या साध्या प्रसादिनी सुमध्या अनन्द गुणिनि सर्वलोगोत्तमोत्तमा जयदा जित्वरि जय जय श्री जयशालिनी सुगदा शुभदा सत्या सभा संशोभकारिणी शिवदूती भूतमदी विभूतिर्भूषणान कौमारी कुलजा कुन्दी कुलस्त्री कुलपालिका कीर्ति यशस्विनी भूषा भूष्टा भूत प्रिया सुगुणा निर्गुणाधिष्ठा निष्ठा काष्ठा प्रकाशिनी धनिष्ठा धनधा धान्या वसुधा सुप्रकाशिनी उर्वी गुर्वी गुरुश्रेष्ठा षड्गुणा त्रिगुणात्मिका राज्ञा मात्या महाप्राज्ञा सुगुणा निर्गुणात्मिका महाकुलीना निष्कामा काम काम जीवना काम देव कला राम अभिराम शिव नर्तकि मणि कल्पलदा जाग्रदि दीन वल्सला कार्तिकी कृत्तिका कृत्या अयोध्या विषमा समा सुमन्दा मन्त्रिणि गूर्णा ह्लादिनि क्लेश त्रैलोक्य जननी हृष्टा निर्मां सामलरूपिणि तडाग निम्न जडरा शुष्क मांसास्ति मालिनी अवन्दीमा मधुरा हृद्या त्रैलोक्य पावन क्षमा व्यक्ता व्यक्ता अनेक मूर्ति शारभि भीमनादिनि क्षेमङ्करी शाङ्करी च सर्वसम्मोहकारिणि ऊर्ध्व तेजस्विनि क्लिन्ना महा तेजस्विनि तथा अद्वैता योगिनि पूज्य सुरभि सर्व मङ्गला सर्वप्रियङ्गरि भोग्या धनि पिशिदासना भयङ्गरि पापहरा निष्कळङ्गा वशं ङ्करि आशा तृष्ण चन्द्रकला निद्राणा वायुवेगिनी सहस्र सूर्य सङ्गाश चन्द्र कोडि समप्रभ निशुम्भ शुभ मधुकैडप संहत्रि महिषासुरगादिनि वह्निमण्डलमध्यस्था सर्वसत्त्वप्रतिष्ठिता सर्वाचारवदी सर्वा सर्वदेव कन्या अतिदेवदा दक्ष कन्या दक्षयज्ञ नाशिनी दुर्गतारिणि इज्य पूज्य विभा भूति सत्कीर्तिर्ब्रह्मचारिणि रम्भोरुश्चतुरा रागा जयन्ती वरुणाकुः मनस्विनि देवमादा यशसा ब्रह्मवादिनि सिद्धिदा वृद्धिदा वृद्धि सर्वाद्या सर्वधायिनि आधाररूपिणि धेया मूलाधार निवासिनि आज्ञा प्रज्ञा पूर्ण वदूगा निम्ननाभि सत्यसन्धा दृढव्रता आन्वीषिगि दण्डनीधिस्त्रैस्त्रिदिव सुन्दरी ज्वालिनी ज्वलिनी शैलतनया विन्ध्यवासिनि प्रत्यया घेजरी धैर्या तुरीया विमला तुरा क्षामा दर्शिनि विस्फुलिङ्गिनी भक्तिसिद्धि सदा प्राप्ति प्रकाम्या महिमाणि मा इच्छा सिद्धिर्वशित्वा च ईशित्योर्ध्वनिवासिनी लखिमा चैव सावित्री गायत्री भुवनेश्वरी मनोहरा चिदा दिव्या मनोरमा पिङ्गला कपिला जिह्वा रसज्ञा रसिका रसा सुषुम् योगवदी गान्धारी नवकान्दगा पाञ्जाली रुक्मिणी राधा आराध्या भीमा च राधिगा अमृता तुलसी वृन्दा ैडभि उग्र चण्डेश्वरि वीर जननि उग्रतारा यशोदाख्या देवगी देवमानिदा मानिदा निरञ्जन चित्र देवी क्रोधिनी कुलदीपि कुलरागीश्वरि ज्वाला मातृगा द्राविणी द्रवा योगीश्वरि महामारि भ्राह्मरि बिन्दुरूपिणि दूति प्राणेश्वरी गुप्ता बहुला डामरी प्रभा कुब्जिगा ज्ञानिनी ज्येष्ठा भूचुण्डिल प्रगडा द्राविणी गोपिनी माया काम बीजेश्वरी प्रिया शागम्बरी कोकनदा सुसत्या चा तिलोत्तमा अमेया विक्रमा क्रूरा सम्यक् शीला त्रिविक्रमा स्वस्तिर्हव्यवहा प्रीति रुब्धा धूम्राचिरङ्गदा भिनी विश्वभोगदा धरणी धर त्रिघण्डारोधिनि वश्य सकला शब्दरूपिणि बीजरूपा महामुद्रा वसिनि योगरूपिणी अनङ्ग कुसुमा अनङ्ग मेघला अनङ्गरूपिणि अनङ्ग मदन कामेश्वरी सर्वार्थसाधिका सर्वतन्द्रमयी सर्वमोदिन्यानन्दरूपिणि वज्रेश्वरी च जैनि सर्वदुःख क्षयङ्करी योगयुक्ता ज्वालांशु दुराशया दुराधारा दुर्जया दुर्गरूपिणि दुरन्धा दुष्कृति हरा दुर्ध्यया दुरधिक्रमा हंसेश्वरी त्रिलोकस्ता शागम्भर्यगिणि त्रिकोणनिलया नित्या परमामृतरञ्जिता महाविद्येश्वरी श्वेदा बेरुण्डा कुलसुन्दरी भक्ति संयुक्ता भक्तिभ्या सनातनी भक्तानन्दमयि भक्त भाविदा भक्त शङ्करी सर्विनि सर्वन सर्विणि कुमारी पूजन रदा कुमारी व्रतचारिणि कुमारी भक्ति सुखिनि कुमारी रूपधारिणि कुमारी पूजक प्रीद कुमारी प्रीदि ी सेवक सङ्गा कुमारी सेवकालया आनन्द भैरवि बालभैरवि वडुभैरवि श्मशान भैरवि कालभैरवि पुरभैरवि महाभैरव पत्नी च परमानन्द भैरवि सुरानन्द भैरवि च उन्मादानन्द भैरवि यज्ञानन्दभैरवी च तदा तरुणभैरवी ज्ञानानन्दभैरवी च अमृतानन्दभैरवी महाभयङ्गरि तीव्रा तीव्र वेगा तरस्विनी त्रिपुरा परमेशनि सुन्दरि पुर सुन्दरि पञ्चदशी पञ्चमी पुरवासिनी महासप्तदशी चैव षोडशी त्रिपुरेश्वरि महांकुशस्वरूपा च महाचक्रेश्वरी तदा नवचक्रेश्वरी चक्रेश्वरी त्रिपुरमालिनी राजचक्रेश्वरी राजचक्रेश्वरि महात्रिपुरसुन्दरी सिन्दूर पूर रुचिरा श्रीमत् त्रि सुन्दरी सर्वाङ्ग सुन्दरी रक्ता रक्त वस्त्रोत्तरीयग यवा यावग सिन्दूर रक्त यवा यावग सिन्दूर रक्त चन्दन रूप धृक् निर्मल श्याम केशिनी वज्र मौक्तिक किरीड कुण्डलोज्ज्वल रत्नकुण्डल संयुक्ता स्फुरद्गण्ड मनोरमा

पद्मरागाङ्ग दद्यो तद्धोश्चतुष्कप्रकाशिनि कर्पूरागरुकस्तूरि कुङ्गुम द्रवलेपिद विजित्र रत्न पृथिवी कल्पशाखिदलस्तिदा रत्नदीवस्फुरत्नसिंहासन निवासिनि षट्चक्रभेदन करि सहस्र दल पद्मान्ध चन्द्र मण्डलवर्तिनि ब्रह्मरूपा शिव क्रोडा नाना सुख विलासिनि हर विष्णु विरिञ्जेन्द्र ग्रह नायक सेविता शिवा शैवा च रुद्राणि ताधैव शिवनादिनी महादेव प्रिया देवी ताधैवानङ्ग मेघला दागिनी योगिनी चैव तथोपयोगिनी मदा माघेश्वरी वैष्णवी च भ्रामरी शिवरूपिणि अलम्बुसा भोगवदी क्रोधरूपा सुमेखला गान्धारी हस्ति जिह्वा च इडा चैव शुभङ्गरी पिङ्गला दक्षसूत्री च सुषुम्ना चैव गान्धिनी भगात्मिका भगाधारा भगेशी भगरूपिणी लिङ्गाख्या चैव कामेशी त्रिपुरा भैरवी तथा लिङ्ग लिङ्गस्थ लिङ्गधृ लिङ्गमाला लिङ्गभवा लिङ्गा लिङ्गा च पावगी भगवती कौशगी च प्रेमरूपा प्रियंव्रद गृध्ररूपी शिवारूपा चक्रेशी चक्ररूपधृ निर्जगद्यो आत्मयोनिर्ब्रह्मयोनिर्जगद्योनिरयोनिजा भगरूपा भगस्तात्रि भगिनी भगमालिनी भगात्मिका भगाधारा रूपिणि भगशालिनि लिङ्गाभिधायिनी लिङ्ग प्रिया लिङ्ग निवासिनि लिङ्गस्ता लिङ्गिनि लिङ्गरूपिणि लिङ्ग सुन्दरी लिङ्गनाम सदानन्दा भगनाम सदा गतिः भग नाम सदानन्द लिङ्ग नाम सदा रदिः लिङ्गमाला करा भूष भगमाला विभूषणा भगलिङ्गा मृद भगलिङ्गा मृदात्मिका भगलिङ्गार्चन प्रीदा भगलिङ्गस्वरूपिणी भगलिङ्गरूपा च भगलिङ्ग सुखावः स्वयं स्वयम्भू स्वयम्भू कुसुम प्राणा स्वयम्भू कुसुमोधिदा स्वयम्भू कुसुम स्नादा स्वयम्भू पुष्पतर्पिदा स्वयं भू पुष्पघिदा पुष्पधारिणी भू पुष्पतिलगा स्वयं पुष्पचर्चिदा स्वयं भू पुष्प निरदा स्वयं भू कुसुमाग्रहा पुष्प यज्ञे च स्वयं भू कुसुमालिगा स्वयम्भू पुष्प निजिदा स्वयं भू कुसुमार्चिदा स्वयम्भू कुसुमा दानलालसोन्मत्तमानसा स्वयं भू कुसुमानन्द स्वयं भू कुसुमाधार स्वयम्भू कुसुमाकुला स्वयम्भू पुष्पनिलय स्वयम्भू पुष्पवासिनि स्वयम्भू कुसुमा स्निग्धा स्वयम्भू कुसुमात्मिगा स्वयम्भू पुष्पकरिणि स्वयम्भू पुष्पमालिगा स्वयम्भू कुसुमन्यास स्वयम्भू कुसुमप्रभ

स्वयं भू पूजग प्राज्ञा स्वयम्भू होत्रि स्वयम्भू धातृ स्वयम्भू भक्त स्वयम्भू कुसुमप्रीदा स्वयम्भू पूजग प्रिया स्वयम्भू वन्दगाधारा स्वयम्भू निन्दकान्दगा स्वयम्भूप्रद सर्वस्व स्वयम्भू प्रद पुत्रिणि स्वयम् भूप्रद सस्मेरा स्वयम्भूत शरीरिणि सर्वलोकोद्भवत्प्रीदा सर्वलोकोद्भवात्मिगा सर्वकालोद्भवोद्भावा सर्वलोकोद्भवोद्भव कुण्डपुष्पसमाप्रीति पुष्प समाप्रीदि कुण्ड पुष्पसमारधिः कुण्डगोळोद्भवोद्भवत्प्रीद कुण्डगोळोद्भवात्मिग स्वयंभूर्वा लोकपाविनी कीर्तिर्यशस्विनी मेधा विमेधा सुरसुन्दरी अश्वनी कृत्तिगा पुष्या तेजस्वी चन्द्रमण्डला सूक्ष्म सूक्ष्म प्रदा सूक्ष्म भय विनाशिनी वरदा भयदा चैव मुक्ति बन्ध विनाशिनि कामुकी कामदा क्षान्द कामाख्या कुल सुन्दरि सुखदा दुःखदा मोक्ष मोक्ष दर्ध प्रकाशिनि दुष्टा दुष्टमदी चैव सर्वकार्य विनाशिनि शुक्र धारा शुक्ररूप शुक्र सिन्धु निवास शुक्रालया शुक्रभोगा शुक्रपूजा सदारदि शुक्रपूजा शुक्रहोम शुक्र शुक्रवत्सला शुक्रमूर्ति शुक्रदेहा शुक्रपूजकपुत्रिणी शुक्रस्ता शुक्रिणी शुक्रसंस्पृहा शुक्रसुन्दरी शुक्रस्नादा शुक्रकरी शुक्रसेव्या त्रिशुक्रिणी महाशुक्रा शुक्रभवा सेव्या त्रिशुक्रिणि शुक्राभिधेय शुक्रार्ह शुक्र शुक्रानन्दकरी शुक्र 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 वन्दि शुक्रोत्साह सदा शुक्रपूर्णा शुक्रमनोरमा शुक्र मनोरमा शुक्र शुक्रात्मिका शुक्र संवत् शुक्राकर्षणकारिणि रक्ताशया रक्त भोग रक्त पूजा सदारति रक्त पूजा रक्त होम रक्तस्थ रक्ताख्य रक्तिनि रक्त रक्तसुन्दरी रक्ताभिदेह रक्तार्ह रक्तवन्द वन्दि महारक्त रक्त भव रक्त वृष्टि विधायिनी रक्तस्नादा रक्त प्रीदा रक्त सेव्यादि रक्तिनि रक्तानन्द करी रक्त सदानन्द विधायिनी रक्ता रक्ता रक्त पूर्णा रक्त सेव्यमा रक्तसेवक सर्वस्व रक्त निन्दक नाशिनि रक्तात्मिका रक्त रूपा रक्ताकर्षणकारिणी रक्तोत्साह रक्त व्यग्रा रक्तपान परा शोणिदानन्दजननि कल्लोल स्निग्धरूपिणि साधकान्तर्गदा देवी पार्वती पापनाशिनि साधूनाम् हृदि संस्थात्रि साधकानन्दकारिणि साधकानाम् च जननि साधक प्रियकारिणि साधक प्रचुरानन्द सम्बत्ति सुगदायिनी साधका साधक प्राण साधका सत्त मानसा साधगोत्तम सर्वस्व साधका भक्त रक्तवा साधकानन्द सन्तोष साधकारिविनाशिनी आत्मविद्या ब्रह्मविद्या परब्रह्म कुटुम्बिनि त्रिगूढस्त पञ्चकूडा सर्वकूडा शरीरिणि सर्ववर्णमयी वर्ण जपमाला विधायिनी इति श्रीकालिकानाम्नाम् सहस्रम् शिवभाषितम्